अरे संतोष सं- संतोष आज्ञा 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 सर्वे आज्ञा आज्ञा अस्माकं विधायक महोदयः समागतः। आज्ञा मो आज्ञा नमस्कार संतोष कहूँ आज्ञा संतोष हाँ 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 आपण आसले ठीक अच्छे हाँ धन्यवाद हाँ मत से टिके आउ टिके परे संतोष मत टिके आज्ञा शीघ्र आज्ञा कहि कहतु दो टिके तळे हमर लोक बसचंती गुटे अलगा ये अछि हठात सडन हाँ गुटे हाँ हाँ तनु मते प्रथम टिके कहि दो मु पळेबी कहि हाँ आज्ञा 5-7 मिनिट टिके रहि जी हाँ आज्ञा हाँ केबे हाँ 5-10 मिनिट अपेक्षा करछि हाँ हाँ जाइकी हाँ टिके फास्ट करी मते टिके कर देले मु पळेबी हाँ हाँ आज्ञा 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 सर्वेभ्यो नमो नमः। नमो नमो। कार्यक्रम आरंभ करो तू प्रियंवदा महोदय इदानीं कार्यक्रमस्य आरम्भं करोतु। समयः सञ्जातः। नीलाचल निवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। सर्वेभ्यो नमो नमः। अहमस्मि प्रियंवदा। उपस्थिताः सर्वेषाम् अतिथीनां संस्कृतप्रेमिणाम् अध्यापकानां मम सहपाठिनाम् अस्मिन् कार्यक्रमे स्वागतं करोमि। अद्य अस्माकं निमित्तम् एकं शुभमुहूर्तम् अस्ति। अद्य संस्कृतभारती नवदुर्गस्य 10 दिवसीय संस्कृतसम्भाषण वर्गस्य समापन समारोह अस्ति। पुनः एकवारं सर्वेषां स्वागतं व्याहरामि। कार्यक्रमस्य प्रारम्भे वैदिकमङ्गलाचरण माध्यमेन ईश्वरं स्मरणं कुर्मः। वैदिकमङ्गलाचरण निमित्तम् अहं दीप्तिमयी भगिनीं निवेदयामि। मङ्गलाचरणं प्रस्तुतं करोतु। श्री गुरुभ्यो नमः। हरि ओम। गणपति शृण्वन्नोतिभिश्चीदसादनम् देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रवतु गणेशाय नमः। सरस्वती नमः। श्री गुरुभ्यो नमः। हरि ओम। ओम यश्चन्दसा वृषभो विश्वरूपः छन्दोऽभ्योऽध्यमृता सम्बभूव शमेन्द्रो मेधया स्पृणोतो अमृतस्य देवधारणो भूयासम् शरीरं मे मे मधुकट्टं कर्णाभ्यां भूरि ब्रह्मणः कोसोऽसि मेधया श्रितं मे गोपाय ॐ शान्ति
शांति शांति। धन्यवाद। धन्यवादः भगिनी। लौकिक मंगलाचरण निमित्तम् अहं काजल भगिनीम् आह्वयामि। काजल भगिनी। सर्वेषां नमो नमः। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणाम्बरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिः देवैः सदा वन्दिता सा मा पातु सरस्वती भगवती निःशेषजड्यां प्रहा शुक्लं ब्रह्मविचारसारपरमा माध्यं जगद्व्यापिनीं वीणा पुस्तकधारिणीम् अभयदाम् जाग्यान्धकाराप्रहाम् हस्ते स्फटिकमालिकां विदधतीं पद्मासने संश्रितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां बुद्धिं प्रदां शारदां। धन्यवादः। बहु शोभनं भगिनी। ध्येयमन्त्र निमित्तम् अहं वाल्मीकि महोदयं निवेदयामि। ध्येयमन्त्रं प्रस्तुतं करोतु। सर्वेभ्यो नमो नमः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। धन्यवादः। धन्यवादः महोदय। श्रीमन् संतोष कुमार साहू महोदयं निवेदयामि अतिथीनां परिचयं ददातु। संतोष कुमार साहू महोदय। हरि ओम। सूर्यते आं महोदय। अखंडानंद बोधाय शिष्य संतापहारिणे सच्चिदानंद रूपाय तस्मै श्री गुरवे नमः। मातृभूमि सदा सेव्य मातृभाषा तथैव च भारतं मातृभूमिश्च मातृभाषा हि संस्कृतं। सर्वेभ्यो नमो नमः। संस्कृत भारती उत्कल प्रांत पक्षतः नयागढ़ मंडले आयोजित संस्कृत संभाषण वर्ग से समापन उत्सवे संयुक्ताः मुख्यातिथि महोदया मुख्य वक्तार महोदया सम्मानितातिथि महोदया संस्कृत भारती उत्कल प्रान्तस्य सर्वे कार्यकर्तारः सदस्याः विविधेषु अनुष्ठानेषु समागताः संयुक्ताः अध्यापकाः अध्यापिकाः शिक्षकाः शिक्षिकाः तथा संभाषण वर्गे भागगृहीताः छात्राः बालकाः आदरणीयाः बालकः बालिकाः च सर्वेषां कृते कार्यक्रम पक्षतः अहं हार्दं सुस्वागतं विज्ञापयामि। न केवलं नयागढ़ मंडले इदानीं समग्र भारतवर्षे संस्कृतस्य एक जागरण चलति। अस्मिन् कार्यक्रमे जे समागताः सन्ति महनीयाः परम पूजनीयाः अतिथयः तेषां संक्षिप्त परिचय अहं कारयामि। अद्यतन सभायाम् अद्यतन अस्मिन् कार्यक्रमे जे समागताः सन्ति मुख्यातिथि रूपेण जे माननीयाः सत्यनारायण प्रधान महोदयाः सन्ति। एते महोदयाः अस्माकं रणपुर निर्वाचन मंडली पक्षतः विधायक रूपेण कार्य निर्वहन्ति। एते महोदयाः अपि अस्माकं नयागढ़ जिलायाः योजना बोर्ड अध्यक्ष रूपेण कार्य निर्वहन्ति। एते महोदया अस्माकं जो रक्तदान महदान इति कार्यक्रमस्य एते महोदया अध्यक्ष रूपेण जीवन बिंदु इति कार्यक्रम नयागढ़ जिलायाः अध्यक्षता रूपेण कार्य निर्वहन्ति। एते महोदया अपि अस्माकं नयागढ़
जो विज्ञापन अचल परिषद इति अस्ति इदानीं तु ते महोदयाः 3 अधिक 2000तमतः 8 पर्यन्तम् इत्युक्ते 2003 तः 8 पर्यन्तं नगरपाल इत्युक्ते अस्माकम् अध्यक्षता दायित्व ते निर्वहन्त विविधेषु कार्यक्रमेषु सामाजिक अनुष्ठानेषु एतेषां महोदयानां योगदान अपि अस्ति। एते महोदय अस्माकं कार्यक्रमस्य कृते मुख्यातिथिरूपेण योगदानं कृत्वा अस्माकं कृते मार्गदर्शनं करिष्यन्ति, अस्माकं कृते आशीष प्रदानं करिष्यन्ति। एतेषां महोदयानां कृते अस्माकं सत्यनारायण प्रधान महोदयानां कृते जे परिचय नाम बादल भाई इति तेषां कृते अपि हार्दं सुस्वागतं ज्ञापयामि, अभिनन्दनं करोमि। अस्मिन् कार्यक्रमे मुख्य वक्तारूपेण जे मंचासीनाः सन्ति, समागताः सन्ति, संयुक्ताः सन्ति, ते भवन्ति माननीय आयुष्मन्त षडङ्गी महोदयाः। एते महोदयाः अस्माकं संस्कृत भारती उत्कल प्रान्त पक्षतः अध्यक्ष दायित्व निर्वहन्ति। एते महोदयाः अस्माकं समग्र उत्कले कथं न केवल उत्कले समग्र भारतवर्ष संस्कृतस्य जागरण भवितुम् एते प्रयासरताः सन्ति। एते महोदयाः व्यक्तिगत रूपेण दधिवामन जो महाविद्यालय इति भट्टिली स्थाने बरगड़ जिलायाः इति तत्र अध्यक्षता दायित्व निर्वहन्ति। एतेषां महोदयानां कृते अपि कार्यक्रम पक्षतः हार्दं सुस्वागतम् अभिनन्दनं च विज्ञापयामि। अस्मिन् कार्यक्रमे सम्मानित अतिथिरूपेण जे मंचासीनाः सन्ति, संयुक्ताः सन्ति, ते भवन्ति माननीय केशवचन्द्र राउतराय महोदयाः। एते महोदयाः इदानीं नयागढ़ स्वयंशासित महाविद्यालये इंग्राजी विभागे आंग्ल विभागे अध्यापक रूपेण कार्यरताः सन्ति। एते महोदय अस्माकं विविधेषु स्थानेषु सामाजिक कार्यक्रमेषु अपि ते भाग ग्रहणं कृत्वा योगदानं कृत्वा अस्माकं कृते आशीषं प्रदास्यन्ति। इदानीं ते महोदयाः अपि अस्माकं स्थानीय सरस्वती शिशु विद्यामन्दिर नयागढ़े ते सहसचिव रूपेण अपि दायित्व निर्वहन्ति। अस्माकं संस्कृत कार्यक्रमे अस्माकं उत्कल प्रान्तस्य कार्यकर्तारः सर्वे संयुक्ताः सन्ति। अस्मिन् कार्यक्रमे अस्माकं प्रान्त सम्पादकः उत्कल प्रान्तस्य संस्कृत भारती सम्पादक महोदयः ते अजित कुमार पंडा महोदयः अपि संयुक्ताः सन्ति। एते महोदयाः इदानीं महिला महाविद्यालय बलाङ्गीर स्थाने कार्यरताः सन्ति। अस्माकं कार्यक्रमे संयुक्ताः सन्ति अस्माकं सह सम्पादक महोदयः नवीन कुमार प्रधान महोदयः। एते महोदय शिक्षक रूपेण डीएवी तालचेर मध्ये कार्यरताः सन्ति। अस्माकं मध्ये अस्माकं प्रांत संपर्क प्रमुख रूपेण कार्यरताः सन्ति अस्माकं जयानंद स्वामी महोदय। एते महोदय संस्कृतस्य कृते पूर्णं जीवनं समर्पणं कृत्वा अपि पूर्णकालिक रूपेण सेवारताः सन्ति। अस्मिन् कार्यक्रमे प्रशिक्षण प्रमुख रूपेण अस्माकं कार्यक्रमे सन्ति डॉक्टर मानस रंजन साहू महोदय। एते महोदय व्यक्तिगत रूपेण संस्कृत शिक्षक रूपेण आदर्श विद्यालय धर्मगढ़े कार्यरताः सन्ति। अस्माकं कार्यक्रम अपि अस्माकं माननीय रमाकान्त शाह महोदयः जे साप्ताहिक मूल्यन प्रमुख रूपे कार्यरताः सन्ति, ते महोदय अपि अत्र संयुक्ताः सन्ति। एते महोदय सहायक आचार्य रूपेण शिक्षा विभाग केन्द्रीय विश्वविद्यालय पुरी स्थाने कार्यरताः सन्ति। अस्माकं कार्यक्रमे संस्कृत भारती पक्षतः सर्वे कार्यकर्तारः सदस्याः संयुक्ताः सन्ति। सर्वेषां कृते सुस्वागतं ज्ञापयामि। अस्माकं संघ पक्षतः विविधेषु महाविद्यालयेषु विविधेषु स्थानेषु अध्यापकाः अध्यापिकाः शिक्षकाः संयुक्ताः सन्ति। सर्वेषां कृते कार्यक्रम पक्षतः सुस्वागतं अभिनन्दनं ज्ञापयामि। अस्माकं द्वौ प्रशिक्षकौ जे प्रातः काले एवं सायंकाले अपि कार्यक्रमं 7 दिन यावत् अपि संस्कृतस्य प्रसारार्थं संस्कृतस्य सरल सम्भाषणं कथं करिष्यन्ति छात्राः सर्वे अपि कथं कौशलेन करिष्यन्ति इति ते द्वौ प्रचारकौ ते भवन्ति अजित कुमार साय महोदय जे अपि आदर्श विद्यालये अपि कार्यरताः सन्ति। तथापि समय दत्त्वा अपि सम्भाषण शिबिरं सञ्चालितवन्तः। अस्माकम् अपि सुनील पाणिग्राही अपि ते शिक्षाशास्त्री इति पठन् अपि ते प्रातःकालीन अपि सम्भाषण शिबिरं कृत्वा अस्माकं कृते समय दत्तवन्तः। तर्हि इदानीं समग्र भारतवर्षे अपि संस्कृतस्य जागरणं चलति, नयागढ़े अपि तादृशं भवति। सर्वेषां कार्यकर्तॄणां कृते हार्दं कृतज्ञता ज्ञापयामि। सर्वे अपि कार्यक्रमे भागग्रहणं कुर्वन्ति इति सर्वेषां बालकानां बालिकानां कृते सर्वेषां कृते अहं कार्यक्रम पक्षतः हार्दं अभिनन्दनं कृतज्ञता सुस्वागतं ज्ञापयामि। जयतु भारतं, जयतु संस्कृतं। नमो नमः। धन्यवादः महोदय। भवान् सुचारुरूपेण अतिथीनां परिचयम् अददात्।
इदानीम् अहं श्रीमान् अजित कुमार साहू महोदयम् आह्वयामि वृत्तपठननिमित्तम्। धन्यं हि भारतवर्षं धन्या भारतसंस्कृतिः भारतस्य जनाः धन्या धन्यास्तेषां परम्पराः। संस्कृतभारती नयागढपक्षितः समायोजितस्य संस्कृतसम्भाषणवर्गस्य समापनसमारोहे समुपस्थितान् सर्वानपि अतिथीन् संस्कृतानुरागीन् च प्रणिपत्य अद्यतनं वृत्तपठनं कर्तुम् इहे। सम्भाषणवर्गः प्रान्तपक्षतः यदा सम्पूर्णः जातः तदनन्तरं जयानन्दस्वामी ये सन्ति अस्माकम् उत्कलस्य सम्पर्कप्रमुखाः तेषां शुभकामनया सूचनया मार्गनिर्देशनेन च नयागढे अपि संस्कृतसम्भाषणवर्गः भवतु इति इच्छया अहं पुनः आदित्यनारायणदास महोदयः ये सन्ति संस्कृतशिक्षकाः आवां प्रयासं कृतवन्तौ। तदनन्तरम् अस्माकं संस्कृतभारती उत्कलपक्षतः सहयोगः प्राप्तः। तत्र मानस महोदयः अनन्तरम् अजित पण्डा महोदयः जयानन्द महोदयः रमाकान्त शाह महोदयः एतेषां सर्वेषामपि मार्गदर्शनेन सम्यक् रूपेण 24 दिनाङ्कतः 2 दिनाङ्कं यावत् 10 दिनात्मकः संस्कृतसम्भाषणवर्गः समायोजितः। अस्मिन् वर्गे प्रायः 22,100 छात्राः पञ्जीकृताः आसन्। प्रातः काले 30, प्रारम्भे 30, 35 छात्राः अपठन्। सायंकाले 62, 64 छात्राः आसन्। मध्ये मध्ये केचन नूतनाः प्रविष्टाः भवन्ति स्म। केषाञ्चन समयाभावात् केचन मध्याह्ने अपि पृष्ट्वा पठन्ति स्म। परन्तु एतेषां जिज्ञासां दृष्ट्वा अहं चिन्तयामि यत् भारते प्रत्येकमपि ग्रामे प्रत्येकमपि गृहे जनाः संस्कृतम् इच्छन्ति। तादृशानां जनानां या इच्छा अस्ति संस्कृतं प्रति या प्रीतिः अस्ति तस्याः प्रीतेः इच्छायाश्च सम्माननम् अस्माभिः करणीयम्। तेषां या संस्कृतं प्रति जिज्ञासा अस्ति तस्याः जिज्ञासायाः फलप्राप्तिः यथा भवेत् तस्याः जिज्ञासायाः यथा सफलता भविष्यति तदनुगुणम् अस्माकं संस्कृतशिक्षकाणां सर्वेषामपि दायित्वमस्ति। संस्कृतभाषा कठिना नास्ति, अतीव सरला, लोकभाषा हि संस्कृतम् इति लक्ष्यम् आधारीकृत्य अस्माकं यत् दायित्वमस्ति संस्कृतशिक्षकाणां तद् दायित्वं निर्वोढुम् अहं प्रयतवान्। अस्मिन् कर्मणि मम कृते ये केऽपि सहयोगं कृतवन्तः तान् सर्वान् अपि अहम् अभिनन्दामि। अनन्तरम् अत्र ये उपस्थिताः सन्ति सर्वान् अपि संस्कृतानुरागिन् संस्कृतसेवकान् सुरभारती समुपासकान् सर्वान् अपि अभिवन्द्य अद्यतनं वृत्तपठनं समापयामि। जयतु भारतं जयतु संस्कृतं। नमो नमः। धन्यवादः। धन्यवादः महोदय। इदानीं दीप्तिमयी भगिनीं निवेदयामि एकं गीतं प्रस्तुतं करोतु। ध्येयपथिक साधका कार्यपथे साधय। ध्येयपथिक साधका कार्यपथे साधय। ध्येयपथिक साधका कार्यपथे साधय। मृदुः सन्मधुकिरन् मृदुः सन्मधुकिरन् मातरं सदा स्मरन् मातरं सदा स्मरन्। ध्येयपथिक साधका कार्यपथे साधय। जीवनं न शाश्वतं वैभवं न हि स्थिरं स्वार्थलेपनं विना यत्कृतं हि तच्चिरं। सरलता स्वजीवने
सरलता स्वजीवने चिन्तने सदोच्यता समाज पोषिता वयम् समाज पोषिता वयं समाज पोषकाश्चिरम् ध्येयपथिक साधका कार्यपथे साधय यच्च मनसि चिन्त्यते यच्च कीर्त्यते गिरा तच्च मूर्तरूपतामेति नित्यजीवने जनन्यनन्यचरणयो समर्पित स्वजीवना ध्येय साधन व्रता वयं भवेम संगता ध्येयपथिक साधका कार्यपथे साधय स्मरत्विहाग्रजन्मनां त्यागबलिसमर्पणं सिंहकुलसमुद्भवा सिंहविक्रमा वयं सन्तु कष्टकोटयो भवतु जिघ्नभूषण सकृत्प्रतिज्ञका वयं भजे मनोपलायनं ध्येयपथिक साधका कार्यपथे साधय ध्येयपथिक साधका कार्यपथे साधय मृदुहसन् मधुकिरन् मातरं सदा स्मरन् ध्येयपथिक साधका कार्यपथे साधय ध्येयपथिक साधका कार्यपथे साधय ध्येयपथिक साधका कार्यपथे साधय। धन्यवाद। बहु सुन्दरं भगिनी, धन्यवादः। इदानीं श्री सत्यनारायण महाभागम् अहं निवेदयामि, तस्य वक्तृतया अस्माकम् अनुगृह्णान्तु। सत्यनारायण महोदय। बादल भाई ना कहबे। अस्तु। नमो नमो बादल भाई। अस्तु। अरे हेलो संतोष कहतु बर्तमान बादल भाई कहतु आज्ञा आपण कहतु एबे आज गोटे नूतन पद्धति रे संतोष बाबू एक नुआ नवीकरण कथा करछंती भाषा आंदोलन रे भितरे संस्कृत भाषा को ऊपर छाड़ देली। संस्कृत भाषा को प्राधान्य देबा पई सब भाषा पढ़ी संस्कृत भाषा पिला माने शिखंतु। संस्कृत भाषार आंदोलन भितर समस्त सामिल हुंतु। एथिपाई मु संतोष बाबू को हमर संतोष सर को बहुत बहुत कृतज्ञता ज्ञापन करुछि। समस्त को मोर नमस्कार अभिनंदन जनाऊछि। एक नूतन पद्धति रे संस्कृत भाषा रे पिला मानकु पंचम क्लास टारु एमए पढ़ुथिबा पिला मानकु इन्वॉल्व करी 7 दिन 8 दिन धरी पिला मानकु विभिन्न संस्कृत शिक्षा प्रदान करी गोटे आध्यात्मिक धारा भितरे एवं गोटे श्रृंखला ज्ञान भितरे संस्कृत भाषा जरिए समस्त इन्वॉल्व करी एक नूतन पद्धति सृष्टि करिथिबारु आपण मानकु मु बहुत बहुत धन्यवाद ज्ञापन करुछि, कृतज्ञता ज्ञापन करुछि। नयागढ़ जिले रे ए संस्कृत भाषा रे एक सुंदर पद्धति रो आंदोलन भितरे समस्त निश्चित सामिल हेबे। एक निश्चित एक भाषा रूपक आंदोलन
अंतर्निहित गुण भितर समस्ते निश्चित प्रवेश करेंगे एवं पिलाने या पूर्व मुझे शुणुली जो सुंदर संस्कृत श्लोक द्वारा संस्कृत भाषा द्वारा से आज विभिन्न कथा भी कही पारि प्रवचन भी आगे को दे पारे वेद भगवत गीतार कथा को निश्चित एक जनसाधारण भितर सृष्टि करि पारिबे संस्कृत भाषार कथा ए सुंदर कथा को आपण माने संतोष बाबू जो आयोजन करिसेंती एवं विभिन्न वक्ता मध्य आज आसीचंती ओडिशा स्टेट रु मध्य संस्कृत आंदोलन भितर संस्कृत भाषा भितर थिबा बहुत गुरुजन माने आसीचंती आउ तांकु मोर नमस्कार जनाउछि एवं धन्यवाद ज्ञापन करुछि। आज जो माने अछंती जो माने आज आसीचंती विभिन्न ए भाषा भितर को सपोर्ट करिया पई एवं समर्थन करिया पई एवं ए मीटिंग को सक्सेस करिया पई निश्चित तांको धन्यवाद ज्ञापन करुछि। जो पिला माने जोग दैछन 7-8 दिन धरी ए संस्कृत भाषा भितर जोग दै ताको बढ़ाइया पई चेष्टा करिसंती तांको मते बहुत बहुत धन्यवाद देबी पेरेंट्स मानकु पितामाता मानकु सर्वशेष रे समस्त महामान्य अतिथि मानकु एवं मोर साना भाई संतोष कुमार साहू को जे गुड़ीपड़ा महाविद्यालय अछंती से एते सुंदर कथा करी समस्त को जोड़ी पारिछंती आम मानकु मध्य भाषा आंदोलन भितर जोड़ी पारिछंती समस्त को धन्यवाद दे आज ये संस्कृत भाषार आहुरी उत्तर उत्तर उन्नति हो संस्कृत भाषा आंदोलन भितर निजक भी सामिल करिछि विधायक भाव में नुह ना भाई भाव में जिते बड़े आपण मानकर दरकार हम मत निश्चित व्यवहार करेंगे और निश्चित साहाय्य करी एति कोई विदाय नौ। जय हिंद नमस्कार नमस्कार। धन्यवाद महोदय धन्यवाद। इदानीम् अहं श्री आयुष्मन्त षडङ्गी महोदयं निवेदनं करोमि। कृपया अस्माकं ओम नमः गुरुभ्यो गुरुपादुकाभ्यो हरि ओम। किंचित् भावचित्रं न आगच्छति इतोपि उपरि तर्हि किं करणीयम्? किंचित् उपरि करोतु भावचित्रं न आगच्छति भावचित्रं न आगच्छति किंचित् उपरि करोतु। किं कथम् अधुना अधुना आगच्छति वा? नहीं इतोपि करोतु। किं करणीयम्? महोदय किंचित दूरे स्थापयतु यथा भवतः मुखम् आगच्छेत्। हा इदानीं सम्यक् अस्ति। किंचित् इदानीं भवतः कंठतः अधः आगच्छति किंचित् इतोपि। हा दृश्यते वा? दृश्यते। हरि ओम हरि ओम। दृश्यते महोदय दृश्यते। किंचित् दूरे इतोपि भवति। हा इदानीं सम्यक् अस्ति इदानीं सम्यक् अस्ति महोदय इदानीं सम्यक् अस्ति। किंचित् मैं इस बार बोल लीजिए। हरि ओम हरि ओम। महोदय दृश्यते दृश्यते इदानीं। हा इदानीं सम्यक् अस्ति। एवमेव कृत्वा आरम्भं करोतु। हा सम्यक् अस्ति। ओम नमः गुरुभ्यो गुरुपादुकाभ्यो नमः परेभ्यो परपादुकाभ्यो आचार्य सिद्धेश्वर पादुकाभ्यो नमो नमः श्री गुरुपादुकाभ्यो नमो नमः श्री गुरुपादुकाभ्यो। ओम रत्नाकरा धौतपदा हिमालय किरीटिनीं ब्रह्मराजर्षि रत्नाढ्यां वंदे भारत मातरम वंदे भारत मातरम।
संस्कृत भारती उत्कल पक्षतः नयागढ़ जिल्ला मध्ये संचालितस्य संभाषण वर्गस्य समापन सत्रे मुख्य अतिथि महोदयाः अस्माकम् अत्यन्तं लोकप्रिय विधायक महोदयाः मान्यः सत्यनारायण प्रधान महोदयाः विशिष्टातिथिरूपेण विराजमानः मान्यः आंग्ल अध्यापकाः स्वयं शासित महाविद्यालयस्य नयागढ़स्य मान्यः केशवचंद्र राउत महोदयाः वर्गस्य संचालकाः अस्माकं कार्यकर्तारः संस्कृत भारत्याः रथस्य वाहकाः वर्गे भाग गृहीतवन्तः सर्वे सामाजिकजनाः शिक्षार्थिनः अधुना समारोप सत्रे अपि जे भागग्रहीतारः सन्ति सर्वेषां कृते भूयांसि नमांसि अहं संस्कृत भारती उत्कल पक्षतः हार्दं कृतज्ञतां ज्ञापयामि। किमर्थम् इत्युक्ते काव्यशास्त्र विनोदेन काल गच्छति धीमताम् इति यत् शास्त्रवचनम् एते सर्वे प्रमाणं कृतवन्तः। एतादृश कोरोना संकट काले गृहे स्थित्वा संस्कृत शिक्षणे संस्कृत शिक्षा प्रदाने सर्वे नियोजिताः सन्ति। अत्यन्तम् आनन्दस्य विषयः। अतः सर्वेषां कृते अहं संस्कृत भारती पक्षतः कृतज्ञतां ज्ञापयामि। वाक्यद्वयम् उपस्थापयितुं मम कृते यः अवसरः दत्तः तदर्थमपि अहं धन्योऽस्मि। अद्य अस्मिन् प्रसंगे अहं नूनं वक्तुमिच्छामि। अस्माकं प्रिय विधायक महोदयाः तस्य परिचय काले तु अहं ज्ञातवान् महोदयस्य बहु विषये, परन्तु अस्माकं कृते यत् प्रचोदितवन्तः महोदयाः संस्कृत क्षेत्रे भवन्तः गच्छन्तु सर्वदा अहं साहाय्यं कर्तुं सिद्धः अस्मि इति यत् प्रतिवचनं महोदयेन दत्तं तदर्थं संस्कृत भारती पक्षतः वयं सर्वे कृतज्ञाः। अग्रे गन्तुं पुनः अधिकं बद्धपरिकराः भवाम अनेन माध्यमेन। अतः महोदयस्य कृते अत्यन्तं अहं कृतज्ञः अस्मि। अद्यतन प्रसंगे भारतीय संस्कृतेः मूल्य समुच्चय बोधस्य परिचयः संस्कृत भाषा इति विषये किमपि अहं वक्तुम् इच्छामि। तत्पूर्वम् अहं स्मारयितुम् इच्छामि कतिपय घटना। भवन्तः सर्वे जानन्ति अस्माकं स्वामी विवेकानन्दः विदेशेषु भारतीय धर्मस्य प्रचारं कृतवान्। तस्य काषाय कञ्चुक वस्त्रम् एकं, मुण्डे एकं शिरोवेष्टं। सर्वदा एतादृशम् एकमेव वस्त्रं धारयन्तं विवेकानन्दम् एकः वैदेशिकः उक्तवान्, एतादृशम् एकं वस्त्रं भवान् धारयति भवतः कृते लज्जा न आगच्छति। तस्मिन् समये विवेकानन्दः वदति मम कृते किमर्थं लज्जा। स वदति भवतां संस्कृति एतादृशी अस्ति वा, एतादृशी दारिद्र्ययुक्ता वा भवतां संस्कृतिः। तस्मिन् समये विवेकानन्दः वदति भवतां देशे शौचिकाः संस्कृति निर्माणं कुर्वन्तु, चिन्ता नास्ति। शौचिका भवन्तः जानन्ति टेलर जनाः, परन्तु अस्माकं देशे अस्माकं चारित्र्यमेव देशस्य संस्कृतिं निर्माति। एतदेव अस्माकं उभयस्य देशस्य मध्ये भेदः। तर्हि अस्माकं संस्कृतिः कीदृशी भवन्तः विचारयन्तु। अस्माकं संस्कृति विषये अन्य एक उदाहरणमपि दातुम् इच्छामि। गत डिसेम्बर मासे पत्रिकायां संभाषण सन्देश पत्रिकायां पोलैंड देश वास्तव्या एका भगिनी कोरोलिना गोस्वामी महोदया, सा वास्तविकं तु वैदेशिकी अस्ति पोलैंड देशस्य, परन्तु
भारतीय एक एकेन जनेन अनुराग गोस्वामिना सह तस्याः विवाहः जातः। सा अधुना भारतस्य गौरवं सर्वत्र समग्र विश्वे प्रतिपादयितुं बद्धपरिकरा अस्ति। भारतीय संस्कृति निमित्तं सा अत्यन्तं गौरवं च अनुभवति। सा बहु विषयं वदति स्म, किञ्चित् अहं वक्तुम् इच्छामि तस्याः विषये। सा भारतीय जीवनशैली विषये वदति। भारतीय जीवने कथं भारतीय वनवासी जनाः तेषां जीवनदृष्टि कथम् अस्ति, पर्यावरणस्य अनुकूलता तत्र वर्तते, पर्यावरणं नीत्वा ऋतुकालीनं फलमूलादि शाकादीनां सेवनं कुर्वन्ति इत्यादि सब सा वदति। यत् अस्माकं शास्त्रेषु बहु प्रमाणानि सन्ति, गीता मध्ये अपि तदेव निहितम् अस्ति, युक्ताहार विहारस्य युक्तचेष्टस्य इत्यादि। परन्तु अस्माकं दृष्टिः तस्मिन् विषये नास्ति। तर्हि विदेशिनी एका महिला भारतस्य गौरवं वर्धयितुं यत्नमाना, परन्तु वयम् अस्माकं निकटे वयं भारतीयाः इति अस्माकं निकटे वयं संस्कृतज्ञाः इति कृते अपि केषाञ्चित् जनानां मध्ये हीनमन्यता दृश्यते। बहु दुःखस्य विषयः। वयम् आत्मानम् आत्मपरिचयं विस्मरामः। अहं ब्रह्मास्मि इति शास्त्रवचनं वेदवचनं वयं विस्मरामः। तदर्थमेव वयं जीवने कष्टम् अनुभवामः। मरिगला इत्यादि वचनं मु मरिगली अनेन प्रकारेण आदिनं वयं कतिवारम् अस्माकं मरणं भवति तस्य कल्पना अपि नास्ति। कवि राधानाथ वदति, धिक धिक शतधिक धिकय मन्त्रणा भीरुभावो वहितुम्भे मृतये जगते। परन्तु हे भ्रातरः भगिन्यः, आत्मपरिचयः अहं ब्रह्मास्मि इति वेदवचनं यदि अस्माकं मनसि आगच्छति, सततं निर्गच्छति, कदापि नैराश्यम् अस्माकं मनसि न आगमिष्यति, यस्मिन् विषये अस्माकं दृष्टिः न भवति। अन्य एका घटनाम् अहं वक्तुम् इच्छामि। कति वर्षेभ्यः पूर्वं वयमपि महोदयेन सह मिलितवन्तः। कृष्णचन्द्र रथशर्मा महोदयः कटक मध्ये, कटक नगरे निवसति। स वदति, स एकवारं चिन्तितवान् पञ्जिका मध्ये कथं निषेधः वर्तते, द्वादशी तिथौ पोतिका शाकस्य भक्षणं निषिद्धम्, किमर्थम् इति विचारं कृत्वा कृषि गवेषणागार कटकस्य यः निदेशकः डॉक्टर कुलमणि सामल तस्मिन् समये आसीत्, तस्य परामर्शं नीत्वा एक पेटिका मध्ये एक पोतिका शाकस्य पूरणं कृत्वा बांगालोर नगरं प्रति तत् प्रेषितम्। अस्माकं विचारः एतत् एषा कथा वर्तते, एतत् किं सत्यं भवितुम् अर्हति वा? परन्तु हे भ्रातरः, हे भगिन्यः, अत्र अपि वैज्ञानिकता वर्तते। अधुना वैज्ञानिकाः प्रमाणं कृतवन्तः। कथं? थाईलैंड देशस्य वैज्ञानिकाः ते गवेषणां कृतवन्तः। किं? 27 मातृगर्भे स्थित यदा शिशोः 27 सप्ताह व्यतीतः भवति, 27 सप्ताह, तस्मिन् समये शिशुः शब्दं ज्ञातुं पारयति, श्रोतुं पारयति, अवगन्तुं पारयति। परीक्षा कथम् आसीत्? तस्मिन् काले शिशोः कर्णे मातुः कर्णदेशे गर्भस्थ गर्भिणी मातुः कर्णे ट ट ट इति श्रावितम्। शिशोः जन्मनः अनन्तरं ट इति श्रावितम्। शिशोः जन्मनः अनन्तरं पञ्चमे दिने
अथवा षष्ठे दिने शिशोः कर्णे ट ट ट इति श्रावितम् तदा ईजी रिपोर्ट पॉजिटिव आसीत् सकारात्मकम् आसीत् परिचयात्मकम् आसीत् यदा तत्र ट ठ ट इति श्रावितं तदा परिचय तस्य नास्ति नेगेटिव आसीत् ईजी रिपोर्ट तर्हि भवन्तः चिन्तयन्तु कीदृशम् अस्माकं भारतीय जीवने वैज्ञानिकता वर्तते अन्य एक विषयम् अहं वक्तुम् इच्छामि भारतीय जीवने योगेन जीवनयापनं योगेन शरीरत्यागः आसीत् नैकानि उदाहरणानि पुराणेषु शास्त्रेषु सन्ति उदाहरणस्वरूपं वक्तुं शक्यते श्रीमद्भागवतस्य चतुर्थ स्कन्धे 23 अध्याये पृथुराजस्य प्रसङ्गः पृथुराजः केन प्रकारेण किं शरीरत्यागं कृतवान् परन्तु अधुना अस्माकं कृते इच्छा मृत्योः अपि अधिकारस्य आवश्यकता अभवत् यः देशः ज्ञान विज्ञानस्य देशः जस्मिन् देशे सर्वे जनाः अतीतकाले ऋषिसदृश जीवनयापनं कुर्वन्तः आसन् योगेनान्ते तनुत्यजामिति कवि कालिदासः अपि रघुवंशे वर्णयति तादृशे देशे अधुना इच्छा मृत्योः अधिकारस्य प्रसङ्गः अपि आगच्छति चिन्तयन्तु वयं कथं शास्त्रतः दूरं गताः एतदर्थमेव संस्कृत सम्भाषणस्य आवश्यकता संस्कृत सम्भाषणं यत्र गच्छति भारतीय विचारधारा तत्र गच्छति शास्त्रानुकूलं जीवनं यापयितुं मार्गप्रदर्शनं मिलति मार्ग उन्मोचितः भवति वयं संस्कृत भारती माध्यमेन यत्र यत्र अस्माकं सन्देशः गतः सम्भाषणस्य आन्दोलनं गतं वयं बारं तत्र पश्यामः केन प्रकारेण शास्त्राधारितं जीवनयापनं कुर्वन्ति अतः एव संस्कृत भारती गत 39 इयर्स 39 वर्षतः संस्कृत भारती न केवलं भारते समग्र विश्वे 20 देशेषु निरन्तरं कार्य संस्कृत एकं कथं जनान्दोलनं भवेत् जीवने प्रत्येकस्य जीवने संस्कृतम् आगच्छेत् तदर्थमेव प्रयासः वयम् अधुना वयं सर्वे भोगसर्वस्वाः जाताः भोगप्रधानं जीवनं त्यागपूत जीवनम् अधुना नास्ति अतिथि देवो भव मातृदेवो भव इत्यादि उपनिषदः वचनम् अधुना किम् अनावश्यकी इति समाजे दृश्यते तदर्थमेव कष्टं तदर्थमेव भारतीय जीवनं व्यस्तं सञ्जातं तदर्थमेव संस्कृत भारती निरन्तरं प्रयासरता गृहं गृहं कथं संस्कृतं गच्छेत् अधुना आनन्दस्य विषयः नयागढ़ जिल्ला मध्ये अस्माकं कार्यमपि वर्धितं यथा भारते षड् ग्रामाः संस्कृत ग्रामाः सन्ति बहूनि संस्कृत कुटुम्बानि सन्ति तद्वत् ग्रामाः सन्ति बहूनि संस्कृत कुटुम्बानि सन्ति तद्वत् अस्माकं नयागढ़ जिल्ला अपि वयं भवेत् संस्कृत वातावरण युक्ता भवेत् एतादृशः प्रयासः करणीयः यथा वयं सर्वे जानीमः नानाजी देशमुख महोदयः सर्वप्रथमं भारते सर्वप्रथमं ग्रामोद्योग विश्वविद्यालयं चित्रकूट नगरे स्थापयित्वा तस्य प्रयासद्वारा 500 ग्रामेषु रामराज्य सदृशं विकसितं रामराज्य सदृशं विकासम् आनीतवान् तद्वत् अस्माकं सर्वेषां प्रयासद्वारा समग्र उत्कले अपि संस्कृत वातावरणं नूनं भविष्यति इति गभीरः विश्वासः आगच्छति तर्हि हे भ्रातरः हे भगिन्यः भारतस्य संस्कृति मध्ये यथा वैज्ञानिकता वर्तते भारतीय शास्त्रेषु अपि विज्ञानं वर्तते तस्य
बहूनि उदाहरणानि सन्ति, परन्तु एकम् अथवा द्वयम् अहम् उदाहरणमपि उपस्थापयितुम् इच्छामि। सर्वे जानन्ति, केवलम् अहं स्मारयितुम् इच्छामि। 1948 तः 1980 पर्यन्तं वर्ल्ड हेल्थ ऑर्गनाइजेशन द्वारा चर्चायाः विषयः आसीत् हू इज हेल्दी, कः स्वस्थः। तस्य उत्तरं समग्र विश्वस्य कोऽपि वैज्ञानिकः दातुं न पारयति। अन्तिमे भारतस्य एव एक चिकित्सकः वैद्यः उत्तरम् उपस्थापितवान् सुश्रुत संहितातः समदोष समाग्निश्च समधातु मलक्रियः इत्यादि। चिन्तयन्तु भारतस्य शास्त्रं कीदृशं विज्ञानयुक्तं वर्तते। तद्वत् IIM इंडियन इंस्टीट्यूट ऑफ मैनेजमेंट बेंगलुरु मध्ये प्रोफेसर महोदय डॉक्टर बी महादेवन तस्य कृते यदा प्रश्नः अभवत् हू इज ए गुड लीडर, तस्मिन् समये महोदय उत्तरं ददाति भगवद्गीतातः समदुःख सुखस्वस्थः समलोष्टास्म काञ्चन तुल्य प्रिया प्रियोधिर तुल्य निन्दात्म संस्कृति इत्यादि। तर्हि भारतस्य शास्त्रमध्ये अपि बहु विज्ञान विषयाः सन्ति, तेषाम् उन्मोचनं, तेषां पुनः रोमन्थनं, लोकपथि आनयनम् अस्माकं सर्वेषाम् उत्तरदायित्वं वर्तते। अतः एव संस्कृत भारती कार्यरता अस्ति। समग्र सर्वे संस्कृतं पठन्तु, अन्यान् पाठयन्तु, जीवनशैली परिवर्तिता भवतु इति एव आशयः। अस्माकं स्ट्रेस मैनेजमेंट अनुदिनं प्रत्येकस्य स्ट्रेस मानसिक चापस्य वर्धनं भवति। वयं सर्वे जानीमः पतञ्जलि महोदयस्य योगसूत्रमाश्रित्य श्री रामदेवः समग्र विश्वे योगस्य आन्दोलनम् आनीतवान्, संस्कृतम् आश्रित्य एव। हे मित्राणि, योगकरणे यः लाभः संस्कृतस्य उच्चारणद्वारा अपि योगस्य लाभः भवति इति वैज्ञानिकाः प्रमाणं कुर्वन्ति। डॉक्टर ट्रेविस महोदय महर्षि विश्वविद्यालय लंडन मध्ये सह प्रमाणम एक्सपेरिमेंट रूपेण प्रमाणं कृतवान्। रीडिंग और लिसनिंग संस्कृत इज इक्विवेलेंट टू योग। तर्हि संस्कृतस्य एकं तु संस्कृतस्य पठन तेन योगस्य लाभः, श्रवणेन योगस्य लाभः। द्वितीयं भारतीय ज्ञानस्य विज्ञानस्य च अवगमनं, तदाश्रित्य जीवनयापनं, सर्वविध लाभः अनेन वर्तते। संस्कृत शिक्षण द्वारा अस्माकं केन्द्र सर्वकारस्य अधुना योजना चलति। नूतन शिक्षा नीति मध्ये नूतन परिकल्पना वर्तते, यत्र इंटरडिसिप्लिनरी प्रत्येक कोऽपि विज्ञानं पठति सः अपि संस्कृतं कथं पठेत्, कोऽपि ललित कलां पठति सः अपि कथं संस्कृतं पठेत्। अनेन प्रकारेण प्रत्येक क्षेत्रस्य जनः संस्कृतं प्रति कथम् आगच्छेत्, संस्कृतमय जीवनयापनं कुर्यात् इति विचारः केन्द्र सर्वकारस्य अपि वर्तते। हे मित्राणि, सर्वेषाम् अस्माकं प्रयासद्वारा संस्कृतस्य एक आन्दोलनम् अपेक्षितं, येन देशस्य समग्र विश्वस्य अपि कल्याणं भविष्यति। पुनः भारतीय विज्ञानं नीत्वा अन्य देशाः पेटेंट यदा कुर्वन्ति, अस्माकं देशस्य ज्ञानम् अन्यत्र न गच्छेत्, वयम् एव तस्य सदुपयोगं कुर्मः। एतदपि अस्माकं लक्ष्यं भवतु। अधिकं किमपि न उक्त्वा अहं विरमामि। जयतु संस्कृतं, जयतु भारतम्। सर्वेभ्यो नमस्कारः। धन्यवादः महोदय। भवन्तः उद्देश्यनि वचनेन वयं सर्वे वृद्धिमन्तः। पुनः पुनः भवतम् अहं धन्यवादं व्याहरामि। इदानीं श्री केशवचन्द्र राउतराय महोदयं निवेदनं करोमि। किञ्चित् अभिवादनेन अस्मान् प्रेरयन्तु।
श्री केशव चंद्र राउत महोदय। श्री केशव चंद्र राउत महोदय। सम्मानित अतिथि केशव राउतराय महोदय कृपया वदन्तु न। सन्ति महोदय इदानीं। केशव भाई वदन्तु। जय जगन्नाथ निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। संस्कृत भारती उत्कल भावचित्रं न आगच्छति किञ्चित् आज्ञा भावचित्रं किञ्चित् अधः करोतु। भावचित्रं न आगच्छति फेसबुक यूट्यूब चलति तदर्थमेव आउ किञ्चित् अधः अधः आज्ञा भावचित्रम् अधः आगच्छति। ଏବେ ଠିକ ଅଛି ତ? ना ना ठीक नहीं इतोपि किञ्चित् ना ना न आगच्छति। ଆପଣ ମୁହଁ ଟିକେ ଦେଖାନ୍ତୁ, ମୁହଁଟା ମାନେ ବେକ ପର୍ଯ୍ୟନ୍ତ ଆସୁଛି ଫଟୋଟା। ତ ମୋର ତ ଠିକ ଆସୁଛି। ଆଉ ଟିକେ ତଳେ କରନ୍ତୁ, ଆଉ ଟିକେ। ହଁ ଏବେ ଠିକ ଅଛି, ଠିକ ଅଛି। আসছে বে ଏବେ ଠିକ ଅଛି ତ? ଏବେ ଠିକ ଅଛି। ହଁ ହଁ ଆଜ୍ଞା। हाँ जय जगन्नाथ। संस्कृत भारती उत्कल पक्ष से जो संभाषण वर्ग समापन उत्सव में मते आपण माने जोगदेवा पे सुजोग देथिबारु मु आपण मानक धन्यवाद जणाउछि। ए समापन कार्यक्रम रे उपस्थित थिबा हम रणपुर लोकप्रिय विधायक सत्यनारायण प्रधान महोदय बाकी जहाँकर बुद्धिमत्ता कथार जना पड़ूला आमर मुख्य वक्ता आयुष्मत षडंगी महोदय, संस्कृत भारतीर कार्यकर्ता वृंद, कार्यक्रम में भाग नहीं समस्त शिक्षार्थी भाई और भौणी माने, गुरुजी गुरुमा माने एवं समस्त संस्कृत अनुरागी बंधुगण, संस्कृत प्रचार प्रसार दिगरे आपण मानकर ए पदक्षेप निश्चित भाव में अभिनंदनीय। तार प्रचार प्रसार कौन आम तो आम भाषा हूँ संस्कृत भाषा ता भारतीय, तेणु से क्षेत्र में प्रचार प्रसार कथा कहले आम कहीं ना जार निजस्व भाषा ताकू प्रचार प्रसार कथा उठू, तेणु ए संपर्क में आमको सचेतन रहा पड़ो। जमी आम निजर भाषा एवं निजर भाषा को आम जो स्थान जो मर्यादा दबा कथा से मर्यादा कोट अवहेला रोचे सरकारी स्तर में हो व्यक्तिगत स्तर में हो, ए संपर्क में आम निश्चित भाव चिंता करने दरकार। आम जानी आम स्कूल कॉलेज रे जो त्रिभाषी नियम भितर आम आसुचे मॉडर्न इंडियन लैंग्वेज हिसाब से प्रथम ओडिया को पढ़ुचे, जन विदेशी भाषा को निश्चित सेकेंड लैंग्वेज भितर शिक्षा नीति भितर पढ़ुचे, तृतीय स्थान में आम आसुचे सांस्कृतिक में हिंदी, कि निश्चित भाव में भल कथा इंग्लीश ओडिया पढ़िया सहित आम अधिकांश पिला संस्कृत अध्ययन करुँच। केवल अध्ययन नुह से बहुत मार्क भी रखुंट 100 ରୁ 100 रखुंट 99 रखुंट, जोटा निश्चित भाव में गोटे गर्वर विषय आम पाई आम जे लोक मैंने संस्कृत अध्ययन प्रति मन अच्छी एवं से भल मार्क भी स्कोर करुँच। यह निश्चित भाव में गोटे प्रेरणादायी कथा। संस्कृत को अधिकांश लोक जिते कथा उठू संस्कृत अध्ययन कथा विभिन्न श्लोक उच्चारण कथा अधिकांश लोक से श्लोक उच्चारण करने चाहूना तार तथा से जोड़ी दौरान गोटे धार्मिक धर्म सहित। संस्कृत एक धर्मीय भाषा नुहे, एक से जानी रखा उचित कहीं संस्कृत लिटरेचर जहाँ अच्छे 90%
धर्म सहित किसी आरंभ कर खगोल भूगोल चिकित्सा दर्शन गणित साहित्य ये सबूर भाषा हूँ संस्कृत तेणु ताकू धर्म सहित जोड़ी दे संस्कृत गोटे भाषा तार से दर्शन आमर दर्शन को संस्कृत भाषा प्रकाशित कराई आमर चिकित्सा विज्ञान अच्छी चिकित्सा विज्ञान भाषा ही संस्कृत तेणु संस्कृत धर्म सहित संस्कृत किसी नहीं तेणु एम निहाती भाव बुझी रखा उचित एवं संस्कृत अध्ययन प्रति ध्यान देवा उचित वेद ठार आरंभ कर रामायण महाभारत भागवत गीता जिते अच्छी सब संस्कृत भाषा ही रचित ये सब मूल भितर हूँ किए मु कौन करवा उचित ए को बेस करके सब शास्त्र रचना कराई तेणु जिते बड़े अध्ययन पंडित मान अध्ययन करती अध्ययन करती से सब सूक्ष्म तत्व को बुझापी से प्रयास करते संस्कृत भाषा जिते सब शास्त्र रचित रचना कर सहित तुलनीय शास्त्र किसी ही नहीं अन्य कौन सी विदेशी भाषा एभरी शास्त्र मिले ना एभरी जिनस मिले ना जहाँ संस्कृत भाषा रचना कराई भाया नालंदा विश्वविद्यालय भाषार बही गुड़ाक ही थिला एवं से संस्कृत भाषा जहाँ को विदेशी माने पोड़ी देले एवं आम संस्कृत भाषार अति महार्घ शास्त्र महार्घ जो ज्ञान गंताघर थिला पोड़ी ध्वंस हो गला तेणु यह निश्चित भाव में भारतीय मान संस्कृत अनुरागी मान निश्चित भाव में यहाँ गोटे बात आम जो संस्कृत अध्ययन करती आम साधारण पंडित आम स्कूल पंडित सार बोली कहू से विज्ञान सार अच्छा गणित सार अच्छा इंग्लिश सार अच्छा समस्त अच्छा कि संस्कृत पंडित कहू एवं प्रकृति से संस्कृत पंडित मैंने बेसी जो मैंने आसुच्च साधारण पैंट सार्ट पिंधिक आसुच्च आम पढ़ला बेले अधिकांश सार थे जो मैंने धोती टे पिंधि पंजाबी टे पिंधि आसते से प्रकृति में पंडित तुल्य वेश भूषा से ऋषि प्रतिमा चेहरा एवं वेशधारी से संस्कृत पंडित मैंने आसी था तेणु आम लोक मैंने पंडित सार बोली कहते पंडित बोली मान्यता दि जाए एवं बहु जो भारतीय भाषा अच्छी कला संगीत नृत्य संस्कृति अच्छी इतिहास अच्छी ये प्रति बहु विदेश शासक विदेशी माने आकर्षित हो भारत वर्ष को आसछन एवं भारतीय कला भारतीय संस्कृति भारतीय संगीत नृत्य को जानिया पाई से माने संस्कृत भाषा को ही अध्ययन करिसंती संस्कृत भाषा को अध्ययन कला परे जे तार गंता घर चाबी पाइचंती एवं से माने साको अध्ययन करिसंती किए ताको आकर्षित हो कि भारत वर्ष रही जाइए तो किए भारत वर्ष विधि निज देश को फेरी जाई सेठी प्रकाश कर प्रचार प्रसार कर द्विधा प्रकाश करे ना से माने केबे निंदा करती ना एवं जिते विदेशी लोक आसी मार्केट आरंभ कर संस्कृत भाषा अध्ययन से कर संस्कृत पंडित से संस्कृत पंडित मान सहित से संपर्क भल थिला एवं से एक आम निश्चित भाव स्वीकार करवा संस्कृत जो प्राचीन भाषा गोटे देव भाषा एवं आम डेड लैंग्वेज कहीपर ना से जीवित भाषा किसी लोक अच्छा किसी गाँ अच्छा जो संस्कृत से कहते गाँव में व्यवहारिक भाषा हूँ संस्कृत तेनाली संस्कृत एक जीवित भाषा जहाँ आम कहते इट इज लैंग्वेज ऑफ मेनी मदर ऑफ मेनी लैंग्वेजेस अनेक भाषार जननी बोली आम कहचे तेणु यार शब्दकोश भी विशाल भारतीय जो संस्कृत भाषार शब्दकोश भी बहुत विशाल आ गोटे कथा हूँ जिते बड़े आमको सब पिलादिने सब पढ़ा जाए विभिन्न श्लोक पढ़ा जाए गणेश श्लोक सरस्वती श्लोक विभिन्न देवादेवी श्लोक भारत माता श्लोक वंदना पढ़ा जाए किए कि पढ़ती किंतु मुझे बड़े अधिक टिके समय इच्छा पाखे पहाड़ आम गाँ चारिपटे पहाड़ अच्छे तुम पहाड़ को जाए से श्लोक गोटे उच्चारण करे से उच्च स्वर श्लोकटा उच्चारण कला जो थ्रिलिंग अनुभव हुए घरे बस श्लोक पाठ कले गुणगुण होगी से लाभ मिले तेणु ए जना पड़े निश्चित भाव में तार प्रभाव मस्तिष्क उपर पड़ुची संस्कृत भाषा उच्चारण कले स्पष्ट भाव उच्चारण कले तार प्रभाव निश्चित भाव में मस्तिष्क पड़े एवं तार से कह जाए संस्कृत हूँ वैज्ञानिक भाषा
ସେଥିରେ ତାକୁ ସଂସ୍କୃତ ଭାଷା ସ୍ପଷ୍ଟ ଭାବେ ଅଧ୍ୟୟନ କଲେ, ପାଠ କଲେ, ସ୍ମରଣ ଶକ୍ତି ବୈଦିକ ମନ୍ତ୍ର ଉଚ୍ଚାରଣ କରିବାର ଅଭ୍ୟାସ କରିବା ଦରକାର। ଏବଂ ସେଟା କଲାବେଳେ ମାନସିକ ସ୍ତରରେ ଯୋଉ ହାଲକା ଲାଗେ, ଯୋଉଟା କୁହାଯାଏ ଅର୍ଥ ମାନସିକ, ତାକୁ ସ୍ପଷ୍ଟ ଭାବରେ ଉଚ୍ଚାରଣ କଲେ ମାଂସପେଶୀର ବ୍ୟାୟାମ ବି ହୁଏ, ବ୍ଲଡ ସର୍କୁଲେସନ ଭଲ ହୁଏ। ତେଣୁ ମସ୍ତିଷ୍କ ସବୁ କଥାକୁ ଖୁବ ସହଜରେ ମନେ ରଖିପାରିବେ ନିଶ୍ଚିତ ଭାବରେ, ଏବଂ ଅନେକ ରୋଗ ଆପଣଙ୍କୁ ଦୂରୀଭୂତ। ଷ୍ଟ୍ରେସ୍ ମ୍ୟାନେଜମେଣ୍ଟ, ପତଞ୍ଜଳିଙ୍କର ଯୋଉ ଯୋଗ ଗ୍ରନ୍ଥ ସବୁ ଅଛି, ସେ ଷ୍ଟ୍ରେସ୍ ମ୍ୟାନେଜମେଣ୍ଟ କଥା କହିଛି, ପାଇଁ ନିଦାନ ଅଛି, ସବୁ ରୋଗର ନିଦାନ ଅଛି। ଯଦି ସଂସ୍କୃତ ଭାଷାକୁ ଆମେ ସ୍ପଷ୍ଟ ଭାବେ ଅଧ୍ୟୟନ କରିବା, ତାର କହୁଥିଲେ ସଂସ୍କୃତ ପଢିଲେ ଯୋଗର ଲାଭ ନିଶ୍ଚିତ ମିଳିବ, ଯୋଗର ଲାଭ ହିଁ ମିଳେ, ଏହା ସତ୍ୟ। ତେଣୁ ସଂସ୍କୃତ ଭାଷା ଅଧ୍ୟୟନ କରିବା ଉଚିତ ଏବଂ ସଂସ୍କୃତ ଭାଷାକୁ ଆସ୍ତେ ଆସ୍ତେ କୁହାଯାଉଛି ଯେ ଯେତେ କମ୍ପ୍ୟୁଟର ପ୍ରୋଗ୍ରାମିଂ ସବୁ ଆସିବନି କି, ସେଥିପାଇଁ ବେଷ୍ଟ ଲାଙ୍ଗୁଏଜ ହେଉଛି ସଂସ୍କୃତ। ଯୋଉ ଏକଥା ମଧ୍ୟ କୁହାଯାଉଛି ଯେ ନାସାର ଯୋଉ ବୈଜ୍ଞାନିକ ମାନେ, ନୂଆ ନୂଆ ବୈଜ୍ଞାନିକ ମାନେ ଆସନ୍ତି, ସେମାନଙ୍କୁ ପ୍ରଥମେ ସଂସ୍କୃତ ଭାଷାର ତାଲିମ ଦିଆଯାଏ। ମେରଙ୍କର ଯୋଉ ସିଦ୍ଧାନ୍ତ ସବୁ ଅଛି ସଂସ୍କୃତରେ, ତାକୁ ପଢନ୍ତି। ଆୟୁର୍ବେଦ ଗ୍ରନ୍ଥ ମୁଁ ଦେଖୁଥିଲି, ଆୟୁର୍ବେଦର ଯୋଉ ଶାସ୍ତ୍ର ସବୁ ଅଛି, ତେବେ ସଂସ୍କୃତରେ ସବୁ ନିର୍ଦ୍ଦେଶ ଅଛି। ଏବଂ ଏବେ କରୋନା କାଳ ଭିତରେ ଆପଣ ଯୋଉ ଶାସ୍ତ୍ରୀୟ ପଦ୍ଧତି, ଯୋଉ ଚିକିତ୍ସା ପଦ୍ଧତି ଅଛି, ତେଣୁ ନାସାର ବୈଜ୍ଞାନିକ ମାନେ ହୁଅନ୍ତୁ, ସେମାନେ ଜାଣିଗଲେଣି ଯେ ସଂସ୍କୃତ ହଉ, ବ୍ୟାକରଣ ହଉ, ଏସବୁ ଜିନିଷ ହଉଛି ବୈଜ୍ଞାନିକ ବିଜ୍ଞାନ ଭିତ୍ତିକ ହେଲା। ତେଣୁ ଏସବୁ ବୈଜ୍ଞାନିକ, ସଂସ୍କୃତ ଏକ ବୈଜ୍ଞାନିକ ଭାଷା, ଏଥିରେ କେବେ ଅସ୍ୱୀକାର କରିହେବ ନାହିଁ ତାକୁ। ତେଣୁ ସଂସ୍କୃତ ଅନୁରାଗୀ ମାନେ କ୍ରମଶଃ ସଂସ୍କୃତ ପ୍ରତି ଆକର୍ଷିତ ହେବା ଦରକାର ଏବଂ ଅଧିକରୁ ଅଧିକ ସେମାନେ ସଂସ୍କୃତ ପାଠ ପ୍ରତି ମନ ଦେବା ଦରକାର। ଏବଂ କିଛି ଦେଶରେ ମଧ୍ୟ କିଛି ଅଛି ଯେଉଁମାନେ ଆମର ଅଫିସିଆଲ ଲାଙ୍ଗୁଏଜ ପ୍ରତି ଅଧିକାଂଶ ସମୟରେ ବିବାଦ ଆସେ। ଉତ୍ତରାଖଣ୍ଡ ସରକାର ଭଳିଆ ସେମାନେ ତ ସଂସ୍କୃତ ଭାଷାକୁ ଅଫିସିଆଲ ଲାଙ୍ଗୁଏଜ ଭାବେ ସେ ଘୋଷଣା କରିଛନ୍ତି ଏବଂ ତେଣୁ ସେଇଟା ଅଫିସିଆଲ ଲାଙ୍ଗୁଏଜ ହେଲେ ଅସୁବିଧା କିଛି ନାହିଁ, ଲୋକମାନେ ସଂସ୍କୃତ ଶିକ୍ଷା କରିପାରିବେ ସହଜରେ ଏବଂ ତାହା ନିଶ୍ଚିତ ଭାବରେ ଲୋକମାନଙ୍କ ପାଇଁ ଉପରେ ଆସିବ, ସଂସ୍କୃତ ଶିକ୍ଷାର ସହଜ ହେବ। ତେଣୁ ସଂସ୍କୃତ ଭାଷା ଯୋଉ ସରଳ ଭାବରେ ଆପଣମାନେ ଯୋଉ ପରିଚାଳନା କରୁଛନ୍ତି କାର୍ଯ୍ୟକ୍ରମ, ଅତି ସଂସ୍କୃତରେ ସବୁ କଥା କହୁଛନ୍ତି, ମୁଁ ଶୁଣିଲି ଏବଂ ଶୁଣିଲା ପରେ ମୋତେ ଲାଗୁଛି ନିଶ୍ଚିତ ଭାବରେ ଆମେ କାହିଁକି ପଢଉଛୁ ଯେ ଇଂଲିଶ ଇଜ ଦ ମୋଷ୍ଟ ଇଜିଏଷ୍ଟ ଲାଙ୍ଗୁଏଜ, ସଂସ୍କୃତ କାହିଁକି ଇଜିଏଷ୍ଟ ଲାଙ୍ଗୁଏଜ ହବନି? ଆମେ ଇଂଲିଶ କଥା କହୁ, ଇମ୍ପୋର୍ଟାନ୍ସ ଅଫ ଇଂଲିଶ ଲାଙ୍ଗୁଏଜ ପଢଉ, ଆମକୁ ଇଂଲିଶ ଇଜ very popular because English is the most easiest language. ଆମେ ଇଂଲିଶ ଠାରୁ ସଂସ୍କୃତ ବି ବହୁତ ଇଜିଏଷ୍ଟ, ସେଇଟା ନିଶ୍ଚିତ ଭାବରେ ଆମ ପିଲାମାନଙ୍କ ପ୍ରତି ସହଜ ହବ ସଂସ୍କୃତ ଶିକ୍ଷା କରିବା ଏବଂ ସହଜ ହେଇଛି, ପିଲାମାନେ ଶିଖୁଛନ୍ତି, କିଛି କହିବାର ନାହିଁ। ତେଣୁ ସଂସ୍କୃତ ଭାଷା ଏକ ସହଜ ଭାଷା, ତାକୁ ସମସ୍ତେ ଶିକ୍ଷା କରିବା ଉଚିତ। ତାକୁ ଶିକ୍ଷା କଲେ ହିଁ ଯାଇକି ଆମ ଭିତରେ ଯୋଉ ଇତିହାସ, ଆମର ଯୋଉ ସଂସ୍କୃତି ଅଛି, ଆମର ଯୋଉ ଦର୍ଶନ ଅଛି, ତାକୁ ଯୋଉ ଚିକିତ୍ସା ଅଛି, ତାକୁ ଜାଣିବାକୁ ହେଲେ ଆମକୁ ସଂସ୍କୃତ ଭାଷା ଶିକ୍ଷାକୁ କରିବାକୁ ପଡିବ। କାହିଁକି? ଏତେ ଗୋଟେ ବହି ଅନୁବାଦ କରି ପଢିବା ସହଜ ନୁହଁ। ଯଦି ନିଜେ ଭାଷାଟା ଶିଖିଗଲେ ତାହେଲେ ଆମେ ସେ ଭାଷାରେ ଆମେ ନିଶ୍ଚିତ ଭାବରେ ବହିକି ପଢିପାରିବା। ମୁଁ ଏଇ କାର୍ଯ୍ୟକ୍ରମକୁ ଯୋଉମାନେ ଆୟୋଜନ କରିଛନ୍ତି, ସେ ଆୟୋଜକ ବର୍ଗଙ୍କୁ ମୁଁ ନିଶ୍ଚିତ ଭାବରେ ଧନ୍ୟବାଦ ଦେବି ଯେ ସେମାନେ ଏଇ କାର୍ଯ୍ୟକ୍ରମ ଆଗକୁ ଜାରି ରଖନ୍ତୁ। ପିଲାମାନଙ୍କୁ ଅଧିକରୁ ଅଧିକ ସଂଖ୍ୟାରେ ଯୋଡ଼ି କେମିତି ପିଲାମାନେ ସଂସ୍କୃତ ଭାଷାରେ ଓଜସ୍ୱିନୀ ବକ୍ତୃତା ଦେଇପାରିବେ, ସଂସ୍କୃତ ତାଙ୍କର ବ୍ୟବହାର ଜୀବନରେ କାର୍ଯ୍ୟକାରୀ ଲଗେଇ ପାରିବେ, ସେଥିପାଇଁ ନିଶ୍ଚିତ ଭାବରେ ତାହା ସହାୟକ ହେବ ଏବଂ ଏହି କାର୍ଯ୍ୟକ୍ରମ ସହାୟକ ହେବ। ଉତ୍କଳ ଭାରତରେ ଏସବୁ ଉଦ୍ୟମକୁ ନିଶ୍ଚିତ ଭାବରେ ପ୍ରଶଂସା କରିବି, ଏହା ଏକ ପ୍ରଶଂସା ଯୋଗ୍ୟ କାର୍ଯ୍ୟ। ଯୋଉମାନେ ଏ କାର୍ଯ୍ୟକ୍ରମ ସହିତ ଯୋଡ଼ି ହେଇକି ଏ କରୋନା କାଳରେ ଏଭଳି ବ୍ୟବସ୍ଥାର ଆୟୋଜନ କରିଛନ୍ତି, ମୁଁ ନିଶ୍ଚିତ ଭାବରେ ତାଙ୍କୁ ଧନ୍ୟବାଦ ଦେବି ଏବଂ ସଂସ୍କୃତ ଭାଷାରେ
आगु को मु निश्चित भाव रे ए दिगरे निश्चित सचेतन हेबी और संस्कृत भाषा शिक्षा करी ए आशा मु पोषण करुची आ मते ए कार्यक्रम में संतोष भाई जोगाजोग करी गोटे ए सुजोग नबार सुजोग पाइबार साहाय्य करथिबारु मु तांको कृतज्ञता जनाउची तथा संस्कृत भारत समस्त आयोजक मानकु प्रणाम अभिनंदन एवं शुभेच्छा जनाउची मोर एतिकरे मो वक्तव्य बंद करुची। जय जगन्नाथ। धन्यवाद महोदय। भवान् सम्यक् उक्तम्। अस्माकं रुधिरे एव संस्कृत भाषा प्रवहति। लोकभाषा संस्कृत आसीत्। इदानीम् एतादृशी कार्यमाध्यमेन अग्रे अपि लोकभाषा भविष्यति इति अस्माकं विश्वासः। पुनः धन्यवादः ज्ञापयामि। इदानीम् अहम् अनुभवकथननिमित्तम् अजय कुमार विश्वाल महोदयं निवेदनं करोमि। श्री अजय कुमार विश्वाल महोदय। समापन समारोह मुख्य अतिथि सम्मानित अतिथि मुख्य वक्ता शिक्षक सर्वेषां नमो नमः। अहम अजय विश्वाल मम अनुभूति उपस्थापन करोमि। जयानंद भ्राता संस्कृतं पठतु इति उक्तवान्। तदर्थम् अहं संभाषण वर्ग प्रति आगतवान्। मम गृहे सर्वे संस्कृत जानन्ति किन्तु दुःखस्य विषय अहं न जानामि। तदर्थे अहं संस्कृतं पठितुं संस्कृत भारतीय वर्ग चलति श्रुत्वा अहं संस्कृत पठितुम् आगतवान्। गत एकदश दिन अभ्यन्तरे अहं बहवः संस्कृतवाक्य ज्ञातवान्। तत्कृते अहं संस्कृतेन वार्तालापं कर्तुं पारयामि। एतत् सम्भाषण वर्गे अजित महोदय हेतु अहं संस्कृत वदितुं सक्षम भवामि। तत्कृते कृतज्ञता ज्ञापनं करोमि। वर्गे जे भागं नीतवन्तः तस्यां कृते अपि धन्यवाद ज्ञापनं करिष्यामि। धन्यवाद। जयतु संस्कृतम, जयतु भारतम। बहुत सुंदर महोदय। श्री कृष्णचंद्र खंडवाल महोदयम् अनुभवं कथनं निमित्तम् आह्वयामि। आयातु महोदय। श्री कृष्णचंद्र खंडवाल महोदय। अस्तु, गीता भगिनी निवेदनं करोमि स्व अनुभवं। कदाचित् कालिन्दी तटविपिन संगीत करवो मुदा भीरिनारी बदन कमला स्वाद मधुप रमा शंभुर ब्रह्मा सुरपति गणेशार्चित पदो जगन्नाथ स्वामी नयन पथगामी भवतु मे। मान्याः सभापतयः, मुख्य अतिथयः, मुख्य वक्तारः, सम्मानित अतिथयः, मञ्चस्नाः प्रातः स्मरणीयाः गुरुवर्याः, अत्र उपस्थिताः मम अग्रजाः, अनुजाः, सहपाठिनः च। अद्य संस्कृत सम्भाषण शिबिरस्य उद्यापन दिवसः भवति। अस्यां सभायां संस्कृत शिबिरानुभूति विषये
किञ्चित् कथयितुम् अहम् इच्छामि। संस्कृत सम्भाषण शिबिरः कथं प्रचलति अहं न ज्ञातवती, परन्तु अस्माकं कक्षायां संस्कृत अध्यापकं श्रीयुक्त अजित कुमार साहू महोदयानां प्रेरणया अहं शिबिरे अंशग्रहणं कृतवती। 10 दिवसात्मक प्रशिक्षण शिबिरः कथं क्षणेनैव समाप्तः कतः अहं न जानामि। शिबिरमाध्यमेन संस्कृतभाषया कथोपकथनं सुकरं सहजसाध्यं च भवेत् इति मम प्रथम अनुभूतिः भवति। शिबिरे अंशग्रहणं कृत्वा मम महान् उपकारः भवति। अधुना अहं यत्किमपि कथयामि तदेव अस्य शिबिरस्य फलम्। शिबिरस्य ये नियमाः सन्ति तैः नियमैः प्रकृतमानवस्य निर्माणः भवेत् इति अहं मन्ये। प्रथमतः अहं समयानुवर्ती भवामि। द्वितीयतः शिक्षकाणां मुखनिसृतवचनं स्वमुखे एव कथम् उच्चारयामि तदर्थं प्रचेष्टा। तृतीयतः संस्कृतभाषया महत्त्वमपि अहं जानामि। चतुर्थतः इयं भाषा अतीव सरला अतीव निर्मला इति मम विश्वासः आयाति। अधुना अहं संस्कृतेन कथयितुं लेखितुं परिष्कृत परिमार्जितं च। अहं संस्कृत सम्भाषण शिबिरे अंशग्रहणं कृत्वा जानामि इयं संस्कृतभाषा आसीत्। यद्यपि किमपि विषये मम सन्देहः आसीत् तर्हि महोदयः तस्य विषयः मां कृते उत्तमरूपेण उपस्थापयन्ति। एवं संस्कृत सम्भाषण शिबिरस्य यदि कोऽपि छात्रः किमपि विषये न ज्ञातः तर्हि महोदयः तस्मिन् विषये सम्यक् रूपेण उपस्थापयन्ति। अस्माकं सम्भाषणकक्षायाः छात्राः कृते महोदयः यत्किमपि प्रश्नं पृच्छति तत् प्रश्नस्य उत्तरं सर्वे छात्राः समीचीनं रूपेण ददन्ति। अहं संस्कृत सम्भाषण शिबिरतः एकं शिक्षां ज्ञातवती जे संस्कृतं केवलं संस्कृतं शिक्षकाणां संस्कृतछात्राणां विषयत्वेन न तिष्ठेत्, संस्कृतं समाजव्यापी भवेत्। भारतीयानां जीवनैः सह संस्कृतं जडितमस्ति। अहं किञ्चित् कथा उत्कलभाषया संस्कृतविषये कथयामि। जेपरि आकाशर तारा रात्रिर अंधकार को दूर करी रात्रि को उज्ज्वल करिथाए एवं दिन रे सूर्यंक किरण रे दिन को उज्ज्वलित करिथाए, सेहीपरि संस्कृत भाषा आम मन रे रही आम भाषा को उज्ज्वल करिथाए। संस्कृत सम्भाषण शिबिरतः अहं क्रियापदानां व्यवहार विषये सम्यक् रूपेण जानामि। संस्कृत शिबिरतः अहं सर्वविषये जानामि। संस्कृत भाषा देवभाषा आसीत्। तदनीन्तनं काले संस्कृतभाषा जनसाधारणस्य कथितभाषा आसीत्। अस्माकं कक्षायाः आरम्भे वयं सर्वे ध्येयमन्त्र गायामः एवं वयं सर्वे ऐक्यमन्त्र गायामः। मम हृदये गर्वमायाति कि अहम् अस्य संस्कृत सम्भाषण शिबिरस्य एका छात्रा अस्मि। अहं संस्कृत सम्भाषण शिबिरतः समयम् एवं संख्या विषये सम्यक् रूपेण जानामि। संस्कृत भाषा न केवलं पण्डितानां भाषा, इयं संस्कृत भाषा समग्र भारतस्य लोकभाषा भवति। संस्कृत शिबिरे अहं जोगं दत्वा मम हृदयम् आनन्देन उत्फुल्लितं भवति। वयं सर्वे संकल्पं कुर्मः, अद्य आरभ्य गृहस्य बहिर्तः संस्कृतभाषा माध्यमेन कथोपकथनं करिष्यामः। तर्हि संस्कृतभाषायाः प्रचारप्रसारं भविष्यामः। रामायणस्य एकं कथम् अहं कथयामि। अशोकवने सीतया सह कया भाषया वार्तालापं करिष्यति इति हनुमान् चिन्तयति स्म। तेन उक्तं यदि वाक्यं वदिष्यामि द्विजतिरिव संस्कृतं रावणं मान्यमानं मां सीताधिता भविष्यति। अहं किञ्चित्
स्लोगन् संस्कृतभाषया वदामि। जयतु संस्कृतं जयतु भारतं संस्कृतं विजय अलमति विस्तरेण मम सम्भाषण काचित् त्रुटि चेत् तर्हि क्षम्यताम्। जयतु भारतं जयतु संस्कृतं। धन्यवादः। धन्यवादः भगिनी, बहु शोभनम्। इदानीं सुचित्रा भगिनीं निवेदनं करोमि, एकं गीतं प्रस्तुतं करोतु। सुचित्रा भगिनी। अस्तु, कोरोना काल इति लघुनाटकनिमित्तम् अहं सर्वे कलाकारं निवेदनं करोमि लघुनाटकनिमित्तम्। धन्यवाद महोदय। मीनाक्षी कोरोना नाटके माता अभिनयं करोमि। धन्यवादः। अहम् अंशुमानः कोरोना नाटके अहं पुत्र अभिनयं करोमि। नाटक आरम्भं करोमि। महोदय। अरे पुत्र, भवान् अत्र पठतु, अहं गच्छामि पाकशालाया मम बहूनि कार्याणि सन्ति। आम् आम्, भवती गच्छतु, अहं पठामि। दिलीप महोदय नास्ति? नास्ति। दिलीप महोदय अरे अंशुमान किं करोति? नल् अधिकं पठित्वा किं करिष्यति? आगच्छतु बहिः गच्छामः। अस्तु चलावः, अहं जनानाम् उक्त्वा आगच्छामि। शीघ्रम् आगच्छतु, प्रतीक्षां करोमि। शीघ्रम् आगच्छतु, प्रतीक्षां करोमि। प्रातः अहं बहिः गच्छामि। किमर्थं? किं कार्यम्? अंशुमान् शीघ्रम् आगच्छतु, विलम्बः भवति, न श्रूयते? दिलीप, मम वाक्य शृणोतु, बहिर्गमनं मास्तु। परं किमर्थं? का समस्या? न जानाति वा? अधुना कोरोना काल, अतः न गच्छतु। मातः, कोरोना तु सामान्य अस्ति। कोरोना रोगी एक सप्ताह एव स्वस्थः भवति, पुनः ग्रामं गत्वा वदति विद्यालये सम्यक् भोजनं मिलति। भवान् सुस्थस्य विषये जानाति, परन्तु प्रतिदिनं भारते सहस्राधिकानां जनानां मरणं भवति। तत्र कारणं कोरोना। यदि आवश्यकता अस्ति तर्हि बहिः गच्छामः वा न? गच्छामः, परन्तु मुखे आवरणिका अवश्यं भवेत्। पुनः गृहम् आगत्य जीवाणुनाशकेन हस्तप्रक्षालनम् आवश्यकम्। ये सर्वदा गृहे तिष्ठन्ति ते किं करिष्यन्ति? ते उष्णजलस्य पानं, स्वच्छताविषये ध्यानम् एवं कोरोनात् रक्षति। अस्तु अंशु, भवान् गृहे एव पठतु, बहिः न गच्छावः। सत्यम्, अधुना भ्रमणं न आवश्यकं, जीवनं। श्रीमान् आदित्य नारायण महोदयं निवेदनं करोमि। श्रीमान् नारायण। सर्वेभ्यो नमो नमः। अद्य अस्माकं नयागढमण्डलपक्षतः
म्यूट् अभवत् महोदय, म्यूट् अभवत् पश्यतु आदित्य महोदय। म्यूट् अभवत् महोदय। श्रूयते वा? आम्, इदानीं श्रूयते। अस्तु। अद्य सर्वेभ्यो नमो नमः। प्रथमतः अद्य संस्कृतभारती नयागढपक्षतः